इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा। आदौ मुख्याः वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना सम्मेलने उक्तं यत् भारतस्य एक्ट ईस्ट पॉलिसी इति प्रतिवेशी प्रथमनीतिः आसियान देशैः सह सम्बन्धे ऊर्जां, गतिं, दिशश्च प्रददाति। प्रधानमन्त्री नरेन्द्र मोदी वियन्नचने आसियान भारतस्य पूर्वीय एशिया शिखर सम्मेलने भागं गृह्णाति। गृहमन्त्रिणा अमित शाहेन उद्योगानां स्तरम् आकारं च प्रवर्धयितुं समाहूतमस्ति। अशेषे देशे दुर्गापूजनोत्सवः धार्मिक हर्षोल्लासेन सह आमान्यते, विशेषतः पूर्वीय भारते। कजाकिस्ताने आस्तानायाम् आयोजितायाम् एशियन टेबल टेनिस स्पर्धा मालिकायां भारतीयेन पुरुषदलेन कांस्य पदकम् अधिगतम्। अपि च आईसीसी महिला 20-20 क्षेप चक्रीय क्रिकेट विश्व चषक स्पर्धा मालिकायाम् अद्य शारजाहे ब वर्गीये द्वन्द्वे बांग्लादेशः वेस्ट इण्डीज दलेन सह स्पर्धिष्यते। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी वियन्नचने आसियान भारतस्य पूर्वीय एशिया शिखर सम्मेलने भागं ग्रहीतुं लाओस देशं सम्प्राप्तवान्। भारतीयाः प्रवासिनः श्रीमोदिनः सस्नेहं स्वागतं कृतवन्तः। प्रधानमन्त्री नरेन्द्र मोदी लाओस देशस्य 2 दिवसीय यात्रायां वियन्नचनं सम्प्राप्तवान्। प्रधानमन्त्रिणः अनया यात्रया परिणामेन आसियान देशैः सह भारतस्य सम्बन्धाः अधिकं सुदृढाः भविष्यन्ति। लाओस देशस्य गृहमन्त्री विलय वोंगे बौद्धाखामः तस्य स्वागतं कृतवान्। श्रीमान् मोदी भारतीय समुदायेन सह अपि अमिलत्। दक्षिण पूर्वीय एशिया देशानां संघटनानि आसियान अस्य 44तमं 45तमं च शिखर सम्मेलनं तदनुगताः अन्यानि च उपवेशनानि ह्यः लाओस देशस्य राजधान्यां वियन्नचने आरब्धानि। उद्घाटनसत्रे लाओस देशस्य राष्ट्रपतिः थामलोन सिसोलिथः आसियान देशान् शान्तेः, स्थिरतायाः, सतत विकासस्य च लक्ष्याणां दिशि कार्यं कर्तुम् आहूतवान्। लाओस देशस्य अध्यक्षतायाम् आयोजितेन आसियान सम्मेलनेन सहैव 27तमम् आसियान चीन सम्मेलनं भारत आसियान इति तथा पूर्वीय एशिया शिखर सम्मेलन सदृशाः अन्ये कार्यक्रमाः अपि आयोज्यन्ते। प्रधानमन्त्रिणा नरेन्द्र मोदिना सम्मेलने उक्तं यत् भारतस्य एक्ट ईस्ट पॉलिसी इति प्रतिवेशी प्रथम नीतिः आसियान देशैः सह सम्बन्धे ऊर्जां, गतिं, दिशश्च प्रददाति। असौ सबलं न्यगदत् यत् 21तम शताब्दी भारत आसियान देशयोः शताब्दी वर्तते। गृहमन्त्रिणा अमित शाहेन उद्योगानां स्तरम् आकारं च प्रवर्धयितुं समाहूतमस्ति। नवदिल्ल्याम् अद्य PhD चैम्बर्स ऑफ कॉमर्स एंड इंडस्ट्री इत्यत्र 49-100तमं वार्षिकं सत्रं सम्बोधयन् श्रीशाहः उक्तवान् यत् देशस्य उद्योगैः बृहत् स्वप्नाः द्रष्टव्याः, ये हि विश्वस्मिन् विश्वे व्याप्ताः भवेयुः। गृहमन्त्रिणा उक्तं यत् एतादृशान् स्वप्नान् साकारीकर्तुं संघटनानि, उद्योगाः च सम्भूय कार्याणि कुर्युः। तेन उक्तं यत् सर्वकारेण 2000 वर्षपुरातनानाम् औपनिवेशिक विधीनाम् अपसारणं कृत्वा समवायाधिनियमे परिष्कारः अपि कृतः, अपि च 49,000 नियमानाम् अनुपालनं च सरलीकृतम्। क्योंकि हमारे सामने प्रधानमंत्री जी ने 2047 जब देश की आजादी की शताब्दी मनाई जाएगी, भारत पूर्ण विकसित राज्य के रूप में दुनिया के सामने खड़ा है।
अशेषे देशे दुर्गा पूजनोत्सवः धार्मिकेन हर्षोल्लासेन सह आमान्यते। पश्चिम बंगाले जनाः दुर्गा पूजन समारोहे सोत्साहं भागं गृह्णन्ति। असम प्रदेशे 4,000-अधिकानि दुर्गा पूजन स्थलानि निर्मितानि। अस्माकं वार्ताहरैः सूचितं यत् पूजन समितिभिः विभिन्नेषु विषयेषु रचनात्मकरीत्या सन्देशं प्रसारयितुम् अस्थायि दुर्गा पूजन स्थलं सज्जीकृतम्। प्रधानमन्त्री नरेन्द्र मोदी नवरात्रस्य 8 दिवसे देव्याः महागौर्याः पूजनं कृतवान्, शुभकामनाश्च प्रदत्तवान्। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयम् कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सूचना प्रसारण मन्त्रिणा अश्विनी वैष्णवेन उक्तं यत् भारतीयं चलच्चित्रं देशे एकता वर्धने महत्वपूर्णां भूमिकां निरवहत्। श्री वैष्णवः एकस्मिन् लेखे उक्तवान् यत् चलच्चित्र विविधता भविष्यस्य कथाः एकं भारतं श्रेष्ठं भारतम्, एक भारत श्रेष्ठ भारत इति दृष्टेः दृढीकरणस्य शक्ताः माध्यमाः सन्ति। ऋतुविभागेन अरुणाचल प्रदेश महाराष्ट्र क्षेत्रेषु 2 दिवसाभ्यन्तरे तीव्रवृष्टेः सम्भावना प्रकटिता। विभागानुसारेण अस्मिन् सप्ताहे तमिलनाडु, पुडुचेरी, कराईकल, तटवर्तीय कर्नाटक, दक्षिण आन्तरिक कर्नाटक क्षेत्रेषु च तीव्रवृष्टिः सम्भाव्यते। ऋतुविभागेन 2 दिवसेषु गुजरात, मध्यप्रदेश, उत्तरप्रदेश, बिहार प्रदेशेषु महाराष्ट्रस्य च केषुचित् क्षेत्रेषु वायव्य प्रावृट् प्रत्यावर्तनस्य सम्भावना प्रकटिता। कजाकिस्तान अस्तानायाम् आयोजितायाम् एशियन टेबल टेनिस स्पर्धा मालिकायां भारतीयेन पुरुषदलेन कांस्यपदकम् अधिगतम्। उपान्त्यचक्रीयायां स्पर्धायाम् अद्य चाइनीज ताइपे दलेन भारतं 0-3 खेलान्तरालैः पराजितम्। फिनलैण्डस्य वाण्टायाम् आर्कटिक ओपन बैडमिंटन स्पर्धा मालिकायां भारतस्य किरण जॉर्जः, लक्ष्यसेनश्च पुरुषाणाम् एकलवर्गे प्राग् उपान्त्यचक्रं सम्प्रविष्टौ। किरणः गतवासरे विश्वमानाङ्कसूच्यां 25 स्थाने वर्तमान ताइवानदेशीय वांग झू वी इत्येतं क्रीडकं 23-21-21-18 इत्येतैः अङ्कान्तरालैः पराजितवान्। अद्यतने द्वन्द्वे सः इण्डोनेशिया देशीयं जोनाथन क्रिस्टिनं सम्मुखीकरिष्यति। अपरतः लक्ष्यसेनः ताइवानस्य चौ तिन चेनेन सह स्पर्धिष्यते। आईसीसी महिला 20-20 क्षेपचक्रीय क्रिकेट विश्व चषक स्पर्धा मालिकायाम् अद्य शारजाहे ब-वर्गीये द्वन्द्वे बांग्लादेशः वेस्ट इण्डीज दलेन सह स्पर्धिष्यते। इयं स्पर्धा भारतीय समयानुसारेण सायं 7:30 आरप्स्यते। गतरात्रौ दुबय्याम् आयोजिते अवर्गीये द्वन्द्वे भारतीय महिला क्रिकेट दलेन श्रीलंकादलं 82 धावनाङ्कैः पराजित्य ऐतिहासिकः विजयः अधिगतः। अन्ते पुनरेकवारं मुख्याः वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना सम्मेलने उक्तं यत् भारतस्य एक्ट ईस्ट पॉलिसी इति प्रतिवेशी प्रथमनीतिः आसियान देशैः सह सम्बन्धे ऊर्जां गतिं च प्रददाति। गृहमन्त्रिणा अमितशाहेन उद्योगानां स्तरम् आकारं च प्रवर्धयितुं समाहूतमस्ति। अशेषे देशे दुर्गापूजनोत्सवः धार्मिक हर्षोल्लासेन सह आमान्यते। इति वार्ताः।